చూడరా అందరూ కూడా ఒక్క నిమిషం క్లీన్ చేసేస్తుందండి ఆవిడ. క్లీన్ చేస్తుంది. ఒక్క నిమిషం సంధావాలియా గోత్రం. సంధావాలియా గోత్రం. నా బ్యాగ్ లో ఒక జన్మకొండలే ఉంటుంది, ఇద్దరివి జన్మకొండలు ఉంటాయి. ముందు అంగారకుడు, అది ఆ పాలు ఇవన్నీ ఇక్కడ ఇచ్చేసేయని చెప్తా. అంగారకుడు బుధుడు, శని, రాహు, కేతువులు వాళ్ళు ఇద్దరికి అమ్మాయి అబ్బాయి అన్నమాట. వాళ్ళిద్దరు కేశవాయ నమః, నారాయణ నమః, మాధవాయ నమః, గోవిందాయ నమః, ఓం శ్రీ గురుభ్యో నమః, హరి ఓం. నమస్కారం జ్యేష్ఠరాజం బ్రహ్మణా బ్రహ్మణస్థానం దేవః గణపతే నమః. ప్రణో దేవి సరస్వతి వాదే భర్వాదినేవతే ధీనామతే శ్రీ మహావరస్వతి నమః. గురుబ్రహ్మ వరదక్షిణ గురుదేవో మహేశ్వర. గురు సాక్షాత్. కూర్చోండి. గురు సాక్షాత్ పరబ్రహ్మ. నించోద్దు, ఎవరు నించోకండి, కూర్చోండి. ఎవరు నించోకూడదు, కూర్చోవాలి. నా బ్యాగులో జన్మకుండలే ఉంటుంది స్వామి. శంకరాచార్య మధ్యమామస్మదాచార్య వయ్యంతాం వందే గురుపరంపరామగస్పరపరాణాంలోకరంగరం మహాగణాన్ సమర్పయామి. మహాగాయ గోడుఘం గురమే దేవ సర్వకాయ. పెరుగు అన్ని ఇక్కడ ఇచ్చేయండి అమ్మా, అన్ని ఒకసారి అందించేయండి. కూర్చోండి. ఇక్కడ ఎవరు లేరా? ఇక్కడ దగ్గరగా ఎవరు లేరా? అది ఓం భద్రం కర్ణే కృష్ణయామదేవ కేశవాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ, ఓం దాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, శంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, నారదమాయ నమః, జనార్దనాయ ఉపేంద్రాయ నమః, కృష్ణాయ నమః. శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. ఓం ఉత్తిష్టంతో భద్రప్రసాదః ఏతే హోంమార్గः ఏతేషాం విరోధేన ब्रह्मकर्ण समारभय देवी गायत्री छंदः प्राणायामे विनियोगः. ओम भोः ओम भुवः ओम स्वः ओम महः ओम जनः ओम नमः चक्रधरवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. అట్టే కూర్చోనన్న వాళ్ళు కూర్చుంటారు. ओम शुभेरवणे मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः तदीयपराध्ये श्वेतपराः कल्पे वैवस्वतन्त्रे कलियुगे प्रथमपादे जम्बोद्वीपे भारतवर्षे भरतखण्डे मेरादक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योरमध्यदेशे लक्ष्मीगणपतिदेवालयसन्निधौ समस्तदेवता ब्राह्मण हरिहरसन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवादि दक्षिणसंवत्सराणां मध्ये अस्ति श्री वसूराम संवत्सरे ओम दक्षिणायने हेमन्तरद पौष्यमासे ओम शुभबहुलपक्षे चतुर्भ्याम लंबोदर चतुर्भ्यां मवासरे भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गणविशेषण विशिष्टायां शुभतदा श्रीपरमेश्वरमत्यस्य परमेश्वरप्रीत्यर्थं यजमानस्य अस्मिन् ग्रामे अस्मिन् देशे लोककल्याणार्थं लोकसुभिक्षार्थं अस्मिन् ग्रामे शतानाम् अनेकोटिभक्तजनानां नानागोत्राणां नानानामधेयानां सहकुटुम्बानां सहबान्धवस्यानां सकलायुरारोग्य अष्टैश्वर्य अभिवृद्ध्यर्थं लक्ष्मीगणाधिपतिदेवता प्रीत्यर्थं क्षामणाम्बरी समस्तादि लोकक्षयार्थं लोकपापविनाशनार्थं लक्ष्मीगणपतिदेवता प्रीत्यर्थं नित्योत्सव पक्षोत्सव मासोत्सव संवत्सर उत्सवादि निर्विघ्नता सिद्ध्यर्थं देवालयानां दिनदिन प्रवर्धमान अभिवृद्धिद्वारा त्वं माध्यमद्वारा त्वं समस्त यान्त्रिकमाध्यमद्वारा वीक्षण भक्तजनानां समानागोत्राणां नानानामधेयानां लोकसुभिक्षार्थं लक्ष्मीगणपतिदेवता प्रीत्यर्थं प्रदोषकाले अद्य विशेषतः लम्बोदर संकष्ट चतुर्थी व्रतदीक्षा सम्पूर्णसिद्ध्यर्थम् अंगारकचतुर्थी व्रतदीक्षा सम्पूर्ण हत्यर्थं महागणदेवताभ्यो नमः. यथाशक्ति विशेष पंचामृत अभिषेकार्चना क्षमकर्म करिष्ये अदङ्गगणसाराधनं करिष्ये गन्धपुष्पाक्षरेर्भ्यर्च्य ओं ग्रहस्य मुखे वस्त्रकण्ठे समासुतः मूलदत्तस्तदा ब्रह्मा मध्ये मातृणाः पक्षोसागराश्रय हत्ति बावसुन्धरा ऋग्वेदहृदये स्वामलधर्मणः अङ्गैश्वेदाश्रमेकसमहमासिताः आकाशे यथा देवत्यरुच्यते वत्यर्यज्ञाशवर्तते आपोदा इदगन्धर्वं विश्वाभोदान्यावः रामसानसम्राडाप शिराडापस्पुराडापश्चम्दागश्याभ
योरेगुष्यावयुष्यावः यमावः सर्वा देवताः भूर्भवस्वरा भव गङ्गेति मय कृष्णे गोदावरस्पदे नमदा सिन्धुकावेरी जलेऽस्मिन् सन्नहिन्दर कावेरीरङ्गभद्रादा अष्टवेण्यादवोदिमे भागिदेविख्याता पञ्चगङ्गा प्रियेतिताः ऋतक्षेकारकाः कलशोदकेन पूजाद्रव्याणि देवम् आत्मानच सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मान सम्प्रोक्ष्य महागणाधिपतिं प्रार्थ्य गणानां गणपतिं हवामहे कलिङ्गलीनां नमस्कारस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनस्कन्दन्नोदितस्य साधनं महागणपतिदेवताभ्यो नमो नमः ॐ मावो इष्टामयभवस्थान ऊर्जेधान हिरण्याक्षते यो वश्चिवतमूलसस्तस्य भाजते हनः विशदेव मातरः तस्मा अरङ्गमामवः यस्य क्षयायुर्मधः आपो जनेधारणः शुद्धोदकस्नानं समर्पयामि शुद्धोदक स्नान आफ्टर अभिषेकम वो तैयार करके बैठो बोलो सब लोग को नमस्कार करके सभी लोग बैठो बोलो थोड़ी देर थोड़ा आराम करो बोलो मैं बाद में मैं आ जाता हूँ मैं बता देता हूँ जल्दी नहीं है आराम से बैठने बस यजमान आना है बस ओम गोष्ठामे भवस्थान ऊर्जेधातना मेरनाक्षते यो वश्चिवतमोरसस्तस्य भाजते हनः विशदेव मातरः तस्मारङ्गमामवः यस्य क्षयायुर्मधः आपो जनेधारणः शुद्धोदकस्नानं समर्पयामि ॐ भद्रं कर्णेम श्रेयामदेवाः भद्रं पश्येमाख्यभिजत्राः जयरङ्गैः स्तुष्टुवागं सस्तनोभिः श्रेम देवहितन्विराजः अस्तिरेन्द्रावृद्धश्चवाः अस्तिनपूढा विश्ववेदाः अस्तिनस्तार्चारिष्टनेमिः अस्तिनाभः ओम शांति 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 ओम लं नमस्ते गणपतये ओम प्रत्यक्षं दत्तमसि अनेन केवलं दत्तासि अनेन केवलं हत्तासि अनेन केवलं धत्तासि అమ్మ మధ్యలో లేవతండి మీరు వాళ్ళే అడ్డుకుంటారు అంతే లేవతండి కూర్చోండి మీరు దయచేసి ఎవరో లేవతండి ప్లీజ్ నించోండి చాలా వాళ్ళకి ఇచ్చేయండి వాళ్ళే తీసుకెళ్తారు అంతా హరినా तत्तमसे तमेव केवलं दत्तासि तमेव केवलं धत्तासि सर्वं भवं नासि तं साक्षादात्मासि नित्यम् अतं वच्मि सत्यं वच्मि अवत्तं मां जय ఇవి తీసేరా అవి తీసి అక్కడ పెట్టేసి సురేష్ ఇవన్నీ తీసి అక్కడ పెట్టేసి कंगनानमया विज्ञानमयासि सर्वं जगदिदन्वत्तो जायते सर्वं जगदिदन्वत्तस्तिष्ठति सर्वं जगदिदन्वयदयमेष्यसि सर्वं जगदिदन्वयत्प्रत्येति तं भौमिनापो नमः तं चत्वारि वा आत्मदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितोऽसि नित्यं तं षड्त्रयात्मकः त्वां योगनाध्यायन्त नित्यं तं ब्रह्मात्मं विष्णुस्तं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भवस्वरा गणादें पूर्णमुच्चार्य अर्णादें सदनन्दनम् अनुस्वारः अर्थें रसितं तारेण रुद्धम् एतत्तवमनस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दरुत्तररूपम् नादस्सन्धानम् सगम्भिता सन्धिः सैषा गणेशविद्या कनकरुचिः विचतुर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशाङ्कुशधारिणम् अनन्यवर्णं मस्तेर्धानं भूषिर्भयम् हस्तल्लम्बोदरं सूत्रकर्णकं भक्तवाहनं भक्तगन्धानक्राङ्गं भक्तकस्प्रेष्टबोधिनं भक्तानिगम्यनं देवं जगत्कारणमच्युतम् आगत्भोजं च सत्कारो जगते पुरुषात्तरम् एवं ध्यायते यो नित्यम् अयोगे योगिनां मनः नमो राजपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः भद्रं दधातु ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि तमेव केवलं दत्तासि तमेव केवलं हत्तासि तमेव केवलं धत्तासि तमेव सततं खड्गजं ब्रह्मासि तं साक्षादात्मासि नित्यम् अतं वच्मि सत्यं वच्मि अवत्तं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचारमवशिष्यम् अवपश्चात्तात् अवपरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्
सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मयः तमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दात्मदेयोऽसि तं प्रत्यक्षं ब्रह्मादि मङ्गलामय विज्ञानमयोऽसि सर्वं जगत् कूर्चो सर्वं जगतिदन्तत्तो जायते सर्वं जगतिदन्तस्ततिष्ठति सर्वं जगतिदन्तजलयमेष्यसि सर्वं जगतिदन्तप्रत्येते तं भौमिरापोऽनुलोनुलो नमः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं मूलत्रयातीतः तं मूलाधारे सदोषनित्यं तं शक्तित्रयात्मकः त्वां योजनाध्यायन्ति नित्यं तं ब्रह्मात्तं विष्णुस्तं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भवस्वरा गणादे पूर्वमुच्चार्य वर्णादे तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरशतं तारेण रुद्धम् एतत्तव मनस्वरूपम् अकारपूर्वरूप अकारो मध्यमरूप अनुस्वारश्चान्त्यरूप बिन्दुरुत्तररूप नादसन्धानम् सगम्भिता सन्धिः सैषा गणेशि विद्या गणकरुचिः यशतृगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्त पाशमं कुशधारिणं रथं च वरदं हस्तेः बिभ्राणं मूषिकध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं भक्तवासदं रक्तगन्धारनित्राङ्गं रक्तपुष्पैः सगोजितं भक्तानिगम्बरं देवं जगत्कारणमच्युतम् आविर्भवतं जुहुष्काद प्रकृतेः पुरुषात्परम् एवं ध्यायतयो नित्यम् अयोगे योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसदाय श्रीवरदमूर्तये नमो नमः भद्रं दधातु ॐ शान्तिः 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 ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि अमेव केवलं कर्तासि अमेव केवलं हर्तासि अमेव केवलं धर्तासि अमेव सर्वं खलुविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अतं वच्मि सत्यं वच्मि अवक्तं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचारमवशिष्यम् अवपश्चात्तात् अवपरस्तात् अवदक्षिणात्तात् अवचोद्धात्तात् अवाधनात्तात् सर्वदा मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मयः तमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दागदेयोऽसि तं प्रत्यक्षं ब्रह्मादि तं ज्ञानमया विज्ञानमयोऽसि सर्वं जगतिदं दत्तो जायते सर्वं जगतिदं दत्तस्तिष्ठति सर्वं जगतिदं वयलयमेष्यसि सर्वं जगतिदं वयप्रत्येते तं भौमिरापोऽनुलोनुलो नमः तं चत्वारि पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे सदोषनित्यं तं शक्तित्रयात्मकः त्वां योजनाध्यायन्ति नित्यं तं ब्रह्मात्तं विष्णुस्तं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भवस्वरो गणादे पूर्वमुच्चार्य वर्णादे तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरशतं तारेण रुद्धम् एतत्तव मनस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगम्भिता सन्धिः सैषा गणेशि विद्या गणकरुचिः यशतृगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रथं च वरदं हस्तेः बिभ्राणं मूषिकध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं भक्तवासदं रक्तगन्धारनित्राङ्गं रक्तपुष्पैः सुपूजितं भक्तानिगम्बरं देवं जगत्कारणमच्युतम् आविर्भूतं च निष्काद प्रकृतेः पुरुषात्तरम् एवं ध्यायतयो नित्यम् योगे योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तम्बोदराय एकदन्ताय विघ्नविनाशने शिवसदाय श्रीवरदमूर्तये नमो नमः भद्रं दधातु ॐ लं नमस्ते गणपतये अमेव प्रत्यक्षं दत्तमसि अमेव केवलं कर्तासि अमेव केवलं हर्तासि अमेव केवलं धर्तासि सर्वं खलुविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अदं वच्मि सत्यं वच्मि अवक्तं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचारोपशिष्यम्
नमश्चात्तादो नमपरस्तादो नमोत्तरात्तादो नमदक्षिणात्तादो नमचोर्धात्तादो नमाधरात्तादो सर्वतो मां पाहि समन्तात् तं वाङ्मयस्तं चिन्मयः नमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दामयोऽसि तं प्रत्यक्षं ब्रह्मादि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतिदं तत्तो जायते सर्वं जगतिदं तत्तस्तिष्ठति सर्वं जगतिदं त्वयिप्रत्येते तं भौमिरापोर्णो नमः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे స్థితోసి నిత్యం పెట్టాను లైవ్ వెళ్తుంది వీడియోలో మధ్యలో వస్తారు తలకే వస్తారు ప్లీజ్ దయచేసి మీరు కింద పెట్టండి అన్ని గిన్నె పెట్టుకోండి అక్కడ గిన్నెలో పెట్టండి నాకంతే తం శక్తిత్రయాత్మకః త్వాం యోగనోధ్యాయం నిత్యం తం బ్రహ్మాస్తం విష్ణుస్తం రుద్రస్తమింద్రస్తం అగ్నిస్తం వాయుస్తం సూర్యస్తం చంద్రమాస్తం బ్రహ్మభూర్భవస్వరం గణాదేం పూర్వముచ్చార్య వర్ణాదేం సునందరం అనుస్వారపరతరః అర్ధేంద్రశిరం तारेण रुद्धम् एतत्तपवनस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दरुत्तररूपम् नादस्सन्धानम् सगम्भिनासन्धिः सैषा गणेशविद्या गणगणशिः अशद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं जगदहस्तम् आशनं विशालिनम् अधञ्जवरब्रह्मस्तेः ध्यानं मोहधयं अष्टलंबोदरं दूतकर्णकं नटवाहनं अष्टगंधानत्रांगं अष्टवस्त्रेष्ठोदनं भक्तायन्दनं देवं जगत्कारणवच्चनं आदत्वयं जगत्कारो हृदये प्रधातनं देवनिधादिगारित्यं अयोगे योगनामरः नमो नारदये नमो गणपते नमः प्रमहवये नमस्ते अष्टलंबोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम शांति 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 ओम नमस्ते गणपतये दक्षं दत्तासि नैव केवलं दत्तासि नैव केवलं हस्तासि नैव केवलं दत्तासि अवाधरात्तादो प्रमदो मां पाहि समन्तात् तं वाङ्मयस्तं चिन्मयः नमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दामयोऽसि तं प्रत्यक्षं ब्रह्मादि तं दानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तो जायते सर्वं जगदं तत्तस्तिष्ठति सर्वं जगदं वेदे मेष्टति सर्वं जगदं प्रत्येति तं भौमिरापोर्णो नमः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे స్థితోసి तं हृदयत्रयात्मकः हितत्रयात्मकः त्वां योगनाध्यायं तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भवस्वरं गणादेः पूर्वमुच्चार्य वर्णादेः सुरन्तरम् अनुस्वारपरतरः अर्धेन्द्रशतं तारेण रुद्धम् एतत्तमनस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दरत्नरूपम् नादस्सन्धानम् जगन्धरासन्धिः सैषा गणेशविद्या गणगणशिः विषद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्तामध्यमे वक्रतुण्डोधीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं विधारणम् अधञ्जवरदं मस्ते रुद्धानं मोषभयम् अत्यल्लम्बोदरं शूर्पकर्णकं नक्तराशतं रक्तगन्धान्विताङ्गं मत्तपुष्पे सवोजिनं भक्तानिकं परं देवं जगत्कारणमच्युतम् आविर्भोजं जगत्कालवृते पुरुषात्तनो दयोगे योगनाम्बरः नमोऽवरातपदे नमो गणपतये अप्रमहवदे नमस्ते सम्भोधराय एकदन्ताय विष्णुनाथाय श्रीवरदमूर्तये नमो नमः नमो ओम शांति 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 ओम नमस्ते गणपतये प्रत्यक्षं दत्तमसि नैव केवलं दत्तासि नैव केवलं हस्तासि सर्वं सर्वं ब्रह्मादि तं साक्षादात्मादित्यं सर्वं वच्मि सत्यं वच्मि अवत्तम्माम् अवतारम् अवश्नोदारम् अवधातारम् अवधातारम् अवानोचारमहित्यम् अवपश्चात्तारो अवपरस्तारो अवोत्तरात्तारो अवदक्षिणात्तारो अवशोद्धात्तारो अवाधरात्तारो सर्वतो मां पाहि समन्तात् ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमञ्जवदे नमः नमस्ते सुधन्मने बाहुभ्यामदे नमः या देहस्वदमाशिवं भगवते नमः
यामशंकरजंतहस्ते शिवांगरमाहिकं से पुरहं जगत त्रिवेणतुधात्मसे प्रधानः सर्वमिच्यक्ष्मसमनासत अध्यवदता प्रथमो देव्या भजग एकश्च सर्वा यम्भयन्तर्वा सजगतधान्यः असव्यस्ताम्र अर्णवृस्मङ्गलः ये चेवागं रुद्रा अभितो दक्षश्वरासः तदा वेशाकं भेडयेमः असव्यावधपदैनग्रे कावडोहतः तदेनं गोपा अदसन्नसन्नहार्यः तेनं कृष्णाभूतं दत्तामयानः नमो सुरेन्द्रवायः प्राक्षायनिरुदे याश्रे हस्तरूपराधाभगवपा वरतिरस्तं हस्तागभेदे विज्ञानावकाशवानस्तमनाभव विद्यन्धनस्कभद्रना यथल्या बाणवागं मुदा अनेकं नस्येन महाभरतसङ्गतिः ఇంకేమొచ్చినా తీసుకోకండి తీసుకోలేరు యాస్మాన్ విశ్వరస్తమేశ్వర ఆరాధయ నమస్తే అస్మాయ ధారానాగరస్తమే మహాభ్యం నమో మహానందమయ జయహనుమః హరిస్మాన్ నమస్తః వరసాయ అస్మదేహం భవేనః నమస్తే సర్వమిత్రేకానః దేవాయ ప్రేమరాయ శుభరాం జగయ శుభాం గారాయ చంద్రాయ నీలకంఠాయ సత్యం జయాయ పరదే సదాశివాయ ఓం మహాదేవాయ నమః నమో హరివాహయ సేనాన్యే జ్ఞాన జయ నమో నమః हरिकेशाय वेदने पुष्टान अदयेन वानम भवस्येतेन अमरेण वानम रुद्राय दाने क्षेत्राण अदयेन वानम सूराय हंसाय वनान अदयेन वानम हरिवाष्टपदे वृक्षाणां अदयेन वानम मंजने वानम कृष्णान अदयेन वानम भवन्तय वानवत्र रोहिणेन अदयेन वानम वृक्षे घोषाय वृन्देवतीनां अदयेन वानम कृष्णवीराय नागदेवतन अदयेन नमः नमस्सहमानाय व्याधनः व्याधनीनां अदयेन वानम सुभान हिंगने तेनाना अमरेण वानम हिंगन यस्तनान अमरेण वानम वञ्जरे वञ्जरे स्थायोना अदयेन वानम चेदवे व्रजरायारण्याना अदयेन वानम स्त्रगावि भोजिखागमद्धवमस्तदा अदयेन वानम समद्धान गंजरद्धक्षन्दाना अदयेन वानम विष्णेशनेक जराय गंजाना अदयेन वानम भवन् मार्गच्च वानम आदन्वानेभ्यः वानम आयच्छद्भ्यश्च वानम सद्भ्य विद्यद्भ्यश्च वानम आशेने पृष्ठजानेभ्यश्च वानम समद्भ्य जागृद्भ्यश्च वानम मस्तिष्ठद्भ्य दावद्भ्यश्च वानम सभाभ्यः सभापतिभ्यश्च वानम अश्वेभ्योऽश्वपतिभ्यश्च वानमः नमः व्याधनेभ्यः लिज्जन्तेभ्यश्च वानम भुवनाभ्यस्त्रिंहतेभ्यश्च वानम गत्सेभ्यः गत्सपतिभ्यश्च वानम वरादेभ्यः राधपतिभ्यश्च वानम गणेभ्यः गणपतिभ्यश्च वानम निरूपेभ्यः विश्वरूपेभ्यश्च वानम महद्भ्यः शल्वकेभ्यश्च वानम रथेभ्यः रथेभ्यश्च वानम रथेभ्यः रथपतिभ्यश्च वानम सेनाभ्यः सेनानिभ्यश्च वानम क्षत्रिभ्यः संघहेतृभ्यश्च वानम मस्तक्षभ्यः रथकारेभ्यश्च वानम वक्कलालेभ्यः कर्मारेभ्यश्च वानम पञ्जिष्टेभ्यः निषादेभ्यश्च वानम भगद्भ्यश्च वानम नवयभ्यः स्वनिभ्यश्च वानम स्वभ्यः शपतिभ्यश्च वानमः नमो भवाय रुद्राय नमः शरवाय च वशपतये नमः नीलग्रीवाय श्रीकंठाय नमः कपत्ने जगत्प्रकेशाय नमः सहस्राक्षाय नमः मेधापृष्ठाय नमः वैष्णवाय नमः रस्वाय नमः मनाय नमः बृहते हरशेषाय नमः वृद्धाधम्पत्ने नमः अग्र्याय प्रथमाय माधवेजाय नमः शीघ्राय शीघ्राय ऊर्व्याय च अस्मन्याय नमः सौदस्याय दीप्याय च नमः ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय च परजाय नमः मध्यमाय च भगर्भाय नमः यज्ञाय बुद्ध्याय नमः स्वाभ्याय अर्हयाय रवायाम्याय क्षेम्याय नमः हल्याय नमः श्लोक्याय सान्याय नमः वन्याय कक्ष्याय नमः शिवाय प्रदेशवाय मानवेनाय च प्रधाय नमः शूराय च अवघण्डते च नमः वर्मिणाय च वरोधनाय च नमः वर्मिणाय वजनाय नमः श्रवतेनाय नमः दन्तभ्याय च अनन्याय नमः रत्नवे पुराय नमः दूताय भयाय नमः लिङ्गनाय च शमने नमः श्लेष्णे वेद यथनाय नमः स्वाहाय धर्मणाय नमः स्तुत्याय वत्स्याय नमः कात्याय नीत्याय नमः सूत्याय सदस्याय नमः नाट्याय विहिन्दाय नमः कूप्याय च पत्याय नमः वश्याय नमः मेघ्याय विद्युत्याय मेघयाय पत्याय नमः वात्याय रेश्म्याय नमः वास्तव्याय वास्तवाय च हराम हर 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 नभ सोमाय रुद्राय नमस्ताम्राय अरुणाय नमः सिंहाय पशुपतये नमः उग्राय भीमाय नमः अग्रे प्रधाय दूरे वदाय नमः अन्द्रे धनेजे नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः
शिवाय शिवधराय नमस्तीत्याय कूल्याय नमः पार्याय च पार्याय नमः प्रदरणाय चोत्तरणाय च नमः दाढ्याय च लाभ्याय नमस्कृत्याय च हेण्याय नमस्कृत्याय च प्रवाह्याय च नमः हिरण्याय प्रवस्याय च नमः गन्धिराय क्षेराय च नमः कभद्दिने च वरस्पये च नमः गोष्ठ्याय हृत्याय नमस्कृत्याय च गेह्याय नमः प्राच्याय परेष्ठाय नमः हृदयाय नरेष्याय नमः पादं सत्याय रस्याय नमः शिष्याय हृत्याय नमः योग्याय रस्याय पूर्व्याय पूर्ण्याय पन्याय बृहत्याय नमः भगवमानाय च अधग्मरे नमः आच्चरते च प्रच्छदते च नमः विष्णुतेभ्यो देवानागम्भृतेभ्यो नमः विष्णुनकेभ्यो नमः विधिन्मत्तेभ्यो नमः आनहतेभ्यो नमः आनेवत्येभ्यः रावेन्द्रस्पदे हृद्रन्यविलोहिता एषां पुरुषाणाम् एषां पशूनां माभैरनाहम एषां किञ्चनामद यावेष्टिमागम शिवास्वाहदेशति शिवास्वस्तिभेषति यानामजीवसे इमागं वक्रायसे गवत्तने हेत्वीराय प्रभरामहे भजम् यथानष्टमहत्पदे चतुष्पदे विश्वं वत्सङ्ग्रामे अस्तन्ननादरं ऋणारुद्रावनामक्षदेवायवसाधेमते यच्छन् जयरास्तमङ्गराजे पदा रस्तानगरसप्तमेदौ आनो महान्तपदमानो अर्भगं मानमुक्तं जपदमानवक्षकम् आनोमधे जगन्मोदमातरं विजयमानस्तनवो सर्वेभ्यः मानस्वोदेनमये मानाय नमः नागो नमः अश्वे शरीरः वीरानुमानग्रहमुदोदे यत्नवसाधेमते आरात्ते गोमुदमुदधे आयुधं विहायगच्छन् असानाय रघुनागं विठ्ठलाभिः नमस्ते स्त्रवः यास्ते सहस्रं देवानस्तनवन्ददाः सहस्रार्धावहवस्त्रहृदयः तासामेषानो भगवत्पराजेनाभागते सहस्रार्धद्वयद्राजभूम्याः तेषागं हरिर्नामसि अस्मिन् महच्च नरेन्द्रक्षेपवाधि नीलक्रीवाश्रिगन्धाः शतवादक्षमाधराः नीलक्रीवाश्रिगन्धादिरमुद्रापुष्टाः ये विद्वेस्पञ्जरानीलक्रीवावलोहदाः ये भूतानामधिपतय विजगादक्रवर्तिनः ये अन्येषु वैविध्यं च पात्रेषु पदोजनान् ये पथा पदक्षेलपदाय प्रदः ये तीर्थानि तदन्धकावन्तरहिङ्गनः ये रावन्दस्य भूयागं तन्तुर्भद्रावस्तरे येषागमहे अमार्त्रेभ्यो यभव्या वेरेन्द्रक्षे ये दिवेशामन्नं वाद परिशमजवस्तेभ्यो दशत्ताचे वासदक्षिणामशप्रदेशे रोदेभ्यो धास्तेभ्यो नमस्तेन वेन्द्रस्मात्समाद्रहसम्भो यन्धेनदानि अयं परं यजामहे रङ्गं पश्यवद्धं भगवाय नमः भक्त्योरक्षीमामदाद योरुद्रात्मा योर्देवोषधि योरुद्राविष्टा भवनादेशरस्मे रुद्राय नमोऽस्तु वेदहर्मेणं माता भक्त्योर्मुख्याशिवरे राक्षरे स्वाहा चरे स्वाहा रोमाविषान्तकः येनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो यजमानानां सर्वलाभमच्युर्णस्य पायुर्वर्धता दीर्घमायोः अग्ना विष्णो सदानुते यमाबद्धञ्च भाञ्जनः यम्नेर्वादे धरागतं राजश्च मे प्रतरश्च मे वैदश्च मे प्रचितश्च मे धीतश्च मे कृतश्च मे वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शिवश्च मे प्राणश्च मे बाणश्च मे व्यारश्च मे हच्च मे चित्तञ्च मे आधीरञ्च मे वाक्च मे मनश्च मे दक्यश्च मे श्रोत्रञ्च मे दक्यश्च मे बलञ्च महोदश्च मे रहश्च वायुश्च मे विराजम आत्मानि मे धनोश्च मे शर्मज मे वरमज मे इङ्घार्ज मे स्थानिज मे बलोगमृज मे शरीराज मे ज्येष्ठञ्च माधवत्यञ्च मे मन्यश्च मे भामश्च मे मश्च मे म्भश्च मे जयमाज मे महिमाज मे वरमाज मे प्रजमाज मे वश्माज मे ग्राहुराज मे वृद्धञ्च मे वृद्धश्च मे सत्यञ्च मे हद्धाज मे जगच्च मे धनञ्च मे हृच्च मे क्रीडाज मे मोदश्च मे दानञ्च मे दृष्टिमानञ्च मे सूक्तञ्च मे सुगतञ्च मे वित्तञ्च मे वेत्तञ्च मे बोधञ्च मे भविष्यच्च मे सकञ्च मे सपदञ्च मर्धञ्च मर्धश्च मे कप्तञ्च मे कप्तिश्च मे मदश्च मे समदश्च मे शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सोमश्च मे भक्तञ्च मे जयश्च मे वस्तश्च मे हच्च मे भगश्च मे भगश्च मे अन्तानि मे भक्तानि मे श्रेयश्च मे भगश्च मे अश्वञ्च मे महश्च मे रञ्जश्च मे नास्तिञ्च मे पूश्च मे प्रभुश्च मे जीवञ्च मे वयश्च मे अभुञ्च मोदञ्च मे यक्ष्मञ्च मे नामयश्च मे देवाश्च मे दीर्घाश्चञ्च मे हरञ्च मे हरञ्च मे पूर्ण
दुर्गाष्टमे सर्वाष्टमे गोधूमाष्टमे असुराष्टमे प्रियङ्गमष्टमे श्यामागाष्टमे निवाराष्टमे अस्माष्टमे मृत्तिकाष्टमे गरयष्टमे वरवदाष्टमे కిందకి పట్టుకోండి जिगदाश्चमे स्पदेश्चमे हिरण्यञ्चमे श्चमे श्रीसिञ्चमे तिलश्चमे श्यामञ्चमे लोहञ्चमे कृष्णमामश्चमे ओं निरदश्चमोषदेश्चमे कृष्णवत्यञ्चमे कृष्णवत्यञ्चमे ग्राम्याश्चमे दशवारण्याश्च यज्ञेन कुलपन्तां वित्तञ्चमे वित्तश्चमे भूतञ्चमे भूतश्चमे वसदमे वसदश्चमे कर्मजमे हत्यश्चमे भुश्चमे वश्चमे विश्चमे विदश्चमे अग्निश्चमे इन्द्रश्चमे सोमश्चमे इन्द्रश्चमे सविताजमे इन्द्रश्चमे सरस्वतीन्द्रश्चमे पूषाजमे इन्द्रश्चमे बृहस्पतिश्चमे इन्द्रश्चमे यज्ञश्चमे इन्द्रश्चमे वरुणश्चमे इन्द्रश्चमे कृष्णा इंद्रश्चमे हातार इंद्रश्चमे विष्णुश्चमे इंद्रश्चमे श्रवण इंद्रश्चमे मरुदश्चमे इंद्रश्चमे विश्वेजमे देवा इंद्रश्चमे पृथिवीजमे इंद्रश्चमे अंतरिक्षञ्चमे इंद्रश्चमे द्योश्चमे इंद्रश्चमे धैर्यमे इंद्रश्चमे मूर्धानमे इंद्रश्चमे प्रजापतिश्चमे इंद्रश्चमे अमोषश्चमे रश्मिश्चमे नाभ्यश्च मेधिपतिश्चमे उपाकोषश्चमे अन्तर्यामश्चमे ऐन्द्रवाजमश्चमे मैत्रावरुणश्चमे आश्विनश्चमे प्रतिप्रस्थानश्चमे शुक्रश्चमे मन्ध्येजमाग्नेयश्चमे वैश्वदेवश्चमे ध्रुवश्चमे वैश्वानश्चमे ग्रहाश्च मेदिग्राह्याश्चमे ऐन्द्राग्निश्चमे वैश्वदेवश्चमे गुरेयाश्चमे माहेन्द्रश्च आदित्यश्चमे सावत्रश्चमे सारस्वतश्चमे पौष्टश्चमे पात्नीयश्चमे हार्योधनश्चमे यतमश्चमे बलिश्चमे वेदश्चमे दृष्टियाश्चमे रावणश्चमे सर्वश्च परमाश्चमे धिजवनेजमे द्रोणकवचश्चमे वाहत्यादे भूतवच्चमे आधवनीश्चमाग्नेधञ्चमे अव्यद्धानञ्चमे ग्रहाश्चमे शरश्चमे रोणाढाश्चमे अजदाश्चमे वदश्चमे स्विगाकारश्चमे अग्निश्चमे हर्मश्चमे अग्निश्चमे सूर्यश्चमे प्राणश्चमे शमेधश्चमे पृथिवीचमे दिदिश्चमे दिदिश्चमे द्योश्चमे यज्ञेन कल्पन्तां वृक्षमे सामचमे स्तमचमे दीक्षादमे वृक्षमे पतञ्चमे होरात्रयोरुष्य बृहद्रन्देवेदा गर्भाश्चमे वत्साश्चमे त्रिविश्चमे त्रिवेजमे यज्ञवाच्चमे तत्योहेजमे पञ्चाश्चमे पञ्चावेजमे त्रिवत्सच्चमे त्रिवत्सादिमे देवाच्चमे तत्योहेजमे अष्टवाच्चमे अष्टवेजमे वक्षादिमे वषादिवश्च मे वेहच्चमे रट्वाञ्चमे धेनश्चमे आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पन्ताम् एकादशमे तस्रश्चमे पञ्चदशमे सप्तदशमे नवदशमे एकादशमे त्रयोदशमे पञ्चदशमे सप्तदशमे नवदशमे एकविंशतिश्चमे त्रयोविंशतिश्चमे पञ्चविंशतिश्चमे सप्तविंशतिश्चमे नवविंशतिश्चमे एकत्रिंशतिश्चमे त्रयस्त्रिंशतिश्चमे चतुस्रश्चमे चतुर्दशमे द्वादशमे षोडशमे विंशतिश्चमे चतुर्विंशतिश्चमे अष्टाविंशतिश्चमे द्वात्रिंशच्चमे हत्रिंशच्चमे चत्वारिंशच्चमे चतुश्चत्वारिंशच्चमे अष्टाचत्वारिंशच्चमे मानश्चत्पदश्च विदश्चतुर्बोधा विष्णेश्चान्त्याजनश्चान्तश्च भुवनश्च भुवनश्चादिश्च यदा देवः तदयज्ञेव देवासुः सूक्तवादिपथिमातरमामाहिंसे मधुमनिष्ये मधुमनिष्ये मधुवक्ष्य मधुवलस्य हृदयं देवेभ्यो वायुज्जानुषोढेन्या मनुष्येभ्यस्तम्म देवावन्तु शोभायै पितरोणवदन्तु ॐ शान्तिः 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 ओम तच्छन्यो रावणेमहे गादिं विघ्नाय गादिं विघ्नपतये दैवे स्वस्तिरस्तनः तद्वारुषेभ्यः उत्पन्निकाधिभेदं शन्नो अस्तुत्यपते शञ्चतुष्पते ओम शान्तिः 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 सहस्रवीरः पुरुषः सहस्राक्ष सहस्रपात् समं विश्वदा वक्ता अस्य लक्षप्रसाङ्गलं तदेव सर्वः यद्भूतं तद्भूतो उदामदत्तस्तेषामः यदन्नेनाभवते एतावानश्चनिमा अतोऽध्यायागश्च पुरुषः आदोऽस्य विष्टाभूतानि विपादस्यापदन्ति वै अवन्त्रमातुतपरेतृजः आदोऽस्यहमात्मनः अतो विश्वञ्चक्रामद शासनानसने अभि अस्मात् विराडजायथ विराजोति पूर्णः जातोऽत्यरच्यत पश्चाद्भवधः यत्पुरुषे रमिषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाद्यम् रेष्मेत्मः शरद्भिः सप्तास्याशन् वरदयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धं पुरुषं वशं तञ्यज्ञं बहिः प्रोक्षन्न रथं जातमकृतः तेन देवायन्त साध्याश्चये अस्मात् यज्ञात् सर्वभवतः अशस्सामादिग्रे छन्दाहं तस्मात् जायत तस्मादश्वाजायन्त एकेतो भयानसः यावः अस्मात् तस्मात्
यादायावयः यत्पुरुषं वदतः यथा विकल्पयन् अङ्गमस्य को बाहो कावोरोपादावच्छेदे ब्राह्मणो श्लोकमासीत् बाहोराजन्यः कुतः पूर्वश्वेत्वेश्यः अद्यागं श्रोत्रो जायत चन्द्रमा मनसो जातः यक्षाः सूर्यो अजायत पादन्दश्चाग्निश्च प्राणात् वायुर्जायत नाभ्यासीदन्तरिक्षं शीर्ष्णोऽद्योः समवर्तत बद्भ्याम्बोधिश्रोत्राद धालोकागण्डकपेन्न वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमहस्तभारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वापदञ्जिलास्ते याता पदस्ताद्यमराजहार चक्रपवित्तान्वधिश्रस्तः अयं विद्वार्हते भवति नान्यक्वं धायनाय विद्यते यज्ञेन यज्ञे सन्ति देवाः धर्माणि प्रथमान्यासन् देहनागं महिमानुसृतन्ते प्रभूरवे साध्याः सन्ति देवाः अभ्यः सम्भूत पृथिव्यरसाच्च विश्वकर्मणः समवर्तदाधि यस्य त्वष्टावजद्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् मेद्वाहुते भवति नान्यक्वं धाविचिदयनाय प्रजापतिश्च जगद्धेयन्तः अजायमानो होदावजायते श्रीराः प्रजां द्वयोनो मरीचीनां पदमिच्छिन्नेतः यो देवेभ्यादपति यो देवानां बृहदः पूर्वो यो देवेभ्यो जातः नमो रजाय ब्राह्मणे अजं ब्राह्मं जनयन्तः देवाग्रहगुरुन् यस्तेवं ब्राह्मणो विद्यात् अस्य देवा संवसे ईश्वरे लक्ष्मीश्वरत्नो अहोरात्रे भाष्ये नक्षत्रादिरूपो अहोरात्रो उत्तममनिधान अममनिधान धर्ममनिधान सञ्जावनेः काललग्नाय काललग्नपदये देवी स्वस्तिरस्त्रः स्वस्तिरमार्गेभ्यः ऊर्ध्वञ्जिकार्भेजनं तन्नास्तुत्यपदे शङ्करस्पदे ॐ शान्तिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मये लक्ष्मीं जातवेदो ममावः तां मावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्चं पुरुषाणहं तस्य पूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं इयं देवमये श्रीरमा देवेन्द्रदां तां सोऽस्मदां हिरण्यप्राकारा मात्रां जनन्तीं तृप्तां तर्पयन्ति पत्ने सदां भद्रवर्णां तामिहावपये श्रियं चन्द्रां प्रभासां यशसा जनन्तीं इयं लोके देवदुष्टामदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेलस्य नान्पाम्बणे आदित्यवर्णे दिवसोऽधि जात अनस्पयस्तवृक्षोदवल्लः तत्सुधान्तमायान्तरायाश्च बाह्या लक्ष्मीः वेदमां देवऋगः कीर्तिश्चरणादः राधरभोगास्तराश्रेष्ठम् कीर्तमद्धम् दुरातमे सत्यवासामनां ज्येष्ठां अलक्ष्मीर्नाशयाम्यहं बोधनमद्धं च सर्वाङ्गणगणेग्रहात् अन्धद्वारान्द्रादृढात् इत्यविष्टाङ्गलेशनीम् ईश्वरीं द्रवहोराणां नाभिहप्रयस्यं श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो अनुदक्काममागोदिं बाधः सत्यमशीमहि योनां योगमन्यस्य श्रीरामयः कर्तमेन प्रजाहोनामैसन्नवगतः दिं मासेने गणे मातर्मध्यमानने आवश्वन्दिघ्राणे विक्लेशने गृहे जदेवीं मातरं धीं मासेने गणे आर्द्राण्यकरणे दृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मये लक्ष्मीं जातवेदममावः आर्द्रां पुष्करणीं पुष्टे पिङ्गलां वर्तमालिनीं चन्द्रां हिरण्मये लक्ष्मीं जातवेदममावः तां मावः जातवेदो लक्ष्मीमपगामिनीं तस्यां हिरण्यमघोरं रावो रात्योस्त्वां इन्द्रेयं पुरुषाणहम् ॐ भाष्यमस्मेधीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्तिः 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 ॐ शान्तिः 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 ॐ महागणपतिदेवताभ्यो नमः ॐ विष्णोर्णकं वीर्याणि स्वयं यस्ताद्धिकानि मममेरगानं योऽस्तमानप्रेषोदकायो विष्णो राजविष्णो कृष्णविष्णोत्मप्रेष्ठ विष्णोऽस्तुरविष्णो ब्रह्मसविष्णो कृष्णनेत्रा यस्य प्रेमाधोऽस्य नरो यत्तदेव वदन्ति यतिमन्दरिक्षा विष्णो रद्दतः यज्ञस्तमदे वीर्याय रगो न देवः कजरोगरिष्ठाः यशगणेश अदक्षभुवनान् विश्वाः परोमात्रया तन्ननाप्रधाना अदेमहित्वमन्वष्टमन्ति हृदयगृहदेवहृद्या विष्णोदेवभक्तं परमस्य वित्से विजक्रमे वशिमेष एदा क्षेत्राय विष्णुहस्यन्न ध्रुवमदोऽस्य गिरियोजनादः रक्षन्तिमानकार
यद्देव प्रतिवेशयेत विचक्रमे सदस्य संहित्वा परावेष्टनस्तवेया अतो देवावन्तनो अतो वस्तविचक्रमे अय्यासुत्तमामिः ब्रह्मश्रमनिक्रमे वेदाङ्गमे पदं नमो नमस्कृतागं करे देवताविक्रमे विष्णुगोपादाभ्यः नो धर्मा भावयन्नो विष्णोस्कर्माणमस्तिरो वदानमस्पते इन्द्रस्येत्यस्यः तद्विष्णोः परमं पदं तदा पश्यन् सूर्यः देवदक्षिरातम् तद्विप्रासो पञ्चमोदागवामस्यमिन्धते विष्णोर्यत्परमं पदं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ धातुपरमादेव शतमूलाशताङ्कुर सर्वगं हरति मे पावन्धूर्वादुष्टप्रणाशने काण्डात् काण्डार्हन्ते परशपरि देवानो दूर्वे पदमहस्ये अस्यास्ते देवे शिवेशमवशा वयम् अश्वक्रान्ते हृदक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि अक्षस्वां पदे पदे महागणपतिदेवताभ्यो नमो नमः ॐ हस्ते मन्यो वेधद्वज्र सहजवोजपश्यति विश्वामानसको साहजामदा समायन्त्वजायज सास्पदे रसः साधास्पदा मञ्जुरिन्द्र मञ्जुरेवासा देवा मञ्जुर्होता वरुणो जातवेदाः मञ्जुं विशालदेवानो शीर्या माहिना मञ्जोतमादा सदोषाः अधीः मञ्जोतमसस्तवीजा तवासा यजविजहरित्रोन अनित्रहानुत्तहादस्यादिष्टा ततोऽन्याभारात्सन्नाः सन्धिमञ्जभरोच्योजा अयं घोरभावोऽभिमातिशः यस्पतिर्सरिक्तः रक्तः आवारस्मात् वोजपुराणाधिदेहि अभागस्तन्नपरेतो अत्र देहस्य प्रेरः अन्त्वामन्याकरद्येहि रामस्वा समानपरेयाजमेः अयं ते समय सर्वानन्दाजेति यनस्ताहरे वस्तुषायः अन्यावत्यन्यघनानावत्सहनाः रस्यो अतोऽध्यापेः दक्षेः दक्षिणतः आमेधा वृत्राणलिङ्गनावपोरे जहोमे तेषणम्मध्व अग्रहौ कामशक्राधमातीराव अयामन्यो शरधामारजं च हर्षामानहृदामारुतः यज्ञेशवायुधा रञ्जितान् यत्तयोधरो अग्ररूपाः अग्निरोन्नादिरक्तामदे नानेर्नस्तहरिहोतेधि अत्वाशप्रणभास्तवेरोरसमानः मृधादस्ता भास्तमन्या अभिमानादिमस्मे जगन्मन्मन्महेद्रोम रुद्रं देवायो रङ्गवायुत्रेभिहमेकम् एको भवनानाथमन्दिरेदोषमः विजयः अगत्तरत्वया विजावेन्द्रं गन्धोषमः विजयायानमः वैदेशकृतीन्द्रादिवानमप्रभो नमस्माकं मन्योधिपापामेह यं देनामाधरे एवं प्रणेमसि विद्मातमस्संज्ञा अवबोधा आभोत्याहदावतारं तत्त्वानो मन्योतहमेध्येति महाधनस्य पुरोहोदसन्तति सन्तुष्टन्दनमभयो समागमः गेन्दनाना प्रक्षत्रपराजदासो अमृणायन्तां धन्वा नागा धन्वा नाजिञ्जायेव धन्वाना देवरा समदोदयेम नश्यत्तोर्वकामगुणो धर्मणा सर्वा प्रतिशोदयेम शान्तावतिवेशमन्तरिक्षं जोर्णोभयन्नमस्तु सर्वतः शान्तिः तन्नो मन्यप्रचोदयात् ॐ महागणपतिदेवताभ्यो नमो नमः लक्ष्मीगणपतिदेवताभ्यो नमो नमः तत्पुरुषोऽभ्यो करुणादेमहे तन्नो तञ्जप्रचोदयात् गजाननं भूतगणादिसेवनं कवित्थजं वरदानमक्षरं समासदं शोकविनाशकारणं नमामि विघ्नेश्वरपादमङ्गलं वागीशाद्या समरसः सर्वार्थानापक्रमे ॐ शन्नावादप्रमदां मातरिश्वाहन्नस्तपदसूर्यः आनशम्भवन्दनस्य गुम्रात्यस्तजयता समठानापच्यदशमादित्यपदेदनः शिवानश्चन्द्रमहोदमुदेकाधरस्त्री आदेव्या हन्द्री शिरादेवास्पशिवास्तमत्वास्तमन्तो भूयास्तमावास्तो स्मर्यवास्तस्य भूया योऽस्मान् वेष्टयञ्च वयं दृष्मः ॐ प्रतिष्ठावन्तो भूयास्तमा प्रतिष्ठाया प्रतिष्ठस्य भूया योऽस्मान् वेष्टयञ्च वयं दृष्मः आवादवाहे वेषदं विवादवाह यद्रवः विश्ववेषदो देवानाम् उदयसे अहोवादो मादासन्धोरावरावदः रक्षम्ने अन्यावादवरान्यो मादयद्रवः यततो मातव्यगृहे मतस्य विद्रेहितः अतो नोदेः जीवसे अतो नोदेः वेषदम् अतो नो महादः पादावादभेषदं शम्भोर्मयोभोर्णो हरे प्रदामसदार्शितो इन्द्रस्य भाषितं द्वाप्रपद्ये सगस्साश्वः अयं मे अस्तरेण भूप्रपद्ये भवप्रपद्ये सुरप्रपद्ये भोद्भवस्सुभप्रपद्ये भायं प्रपद्ये आत्तां देवतां प्रपद्ये श्मानमाघनं प्रपद्ये प्रजापते ब्रह्मघोषं ब्रह्म प्रपद्ये ॐ प्रपद्ये अन्तरिक्षं मुहुर्वन्दरं बृहदग्नयः प्रपदाश्च यावादस्वस्त्यास्वस्त्यमान्तयाः स्वस्त्यास्वस्त्यमानसानि प्राणापानो मृत्योर्मापादं प्राणापानो मामाहादिष्टं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो यथा मयि मेधां मयि प्रजा
मयेन्द्रियन्द्रियं दधातु मय मेधां मय प्रजा मय सूर्योऽभ्यायो दधातु इतरतिविश्वासमेष्टासोपगेभिः तन्नो मित्रोवरुणो हन्ता मामुल्गच्छे अतिसिंहप्रभेवृद्योः अयानश्चित्र आभसदावदस्सखाः अयादृष्टयावत तस्माहत्यावदानः मगम्भिष्टावस्तदः धारिदारदेवसो अभीषणस्यकेनावदाने द्रूणां शतं भवास्योदिभिः मयस्सु पर्णोपधे धृन्द्रं प्रियमेधा अशयोनाथमानाः अबद्धां तमोनोर्महे शन्नो देवीर्विष्टायावो भवन्ति वेदये शन्यो रिष्टावन्तनः ईशानावार्यानाक्षेन्द्रेश्वरशरीराम् अपोयाचार्येषो समित्राण आभृतहस्तादस्मे भूया श्रियोऽस्मान् वेष्टेञ्जवेन्दुष्मः आपोष्टामयोस्तानभूत्यधातन कर्णाक्षते यो वशिवतभोरसस्तस्य आयुदेहनः शरीरमातरः तस्मारङ्गमभोशिक्षः आपो जनेधानः पृथिवी शान्ता साग्निना शान्त सामे शान्त जगं समयत अन्तरिक्षगं शान्तं तद्भाजना शान्त योरिच्छरिवे कावेरिच्छिदा यो शांता साधित्यन शांता सामे शांता सुखम समयतो देवी शांतिरंतरिक्षमो शांति यो शांतिरशांतिरनांतरदिशा शांति अग्निशांतिर्भाजिशांतिरादित्य शांति चंद्रमा शांतिर्नक्षत्राणि शांतिरापशांति ओषधयशांतिर्वनस्पतयशांति गौशांतिरजाशांतिरश्वशांति पुरुषशांतिर्ब्रह्मशांति ब्राह्मणशांति शांतिरेव शांतिः शांतिरमेस्तु शांतिः अयाहकं शांत्या सर्वशांत्या अत्यन्तविचरस्पदे शान्तिं करोमि शान्तिरमेस्तु शान्तिः एह श्रीश्च श्रीश्चतुर्स्वरूपा मेधा प्रतिष्ठा श्रद्धादत्तं धर्मश्चेतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तमाव श्रीश्च ह्रीश्च चतुश्चतपो मेधा प्रतिष्ठा श्रद्धादत्तं धर्मश्चेतानि वामाः शिशवो उदायुषाः स्वायुषो रोषमेनागम् अजयनात्मनिष्पास्तं रामः चक्षुर्देहं पुरस्तात् चक्रमच्चरद अस्येमशतश्रं जीवेमशतश्रं नन्दामशतश्रं मोदामशतश्रं नवामशतश्रं नवामशतश्रं भवनेर्नं योगसूर्यं दृशे नवदगान् महतोर्णवाः वेद्राजमानः मध्या समावशभारोहिताक्षः सूर्यवगस्य मनसापनादो ब्रह्मस्तोदनिकः ब्रह्मण आनेस्थो ब्रह्मण आत्मकमेवनाम्ने చూసావు కదా వాడు చాలా దూరం నుంచి వచ్చారు ఇక్కడికి లండన్ నుంచి వచ్చారు ఇక్కడికి అది వాళ్ళ గురించి టెన్షన్ అన్నమాట ओम शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्ब्रह्मः ब्रह्मणे नमस्ते वायो ममेव प्रत्यक्षं ब्रह्मादि ममेव प्रत्यक्षं ब्रह्म वदिष्यामि अहं वदिष्यामि सत्यं वदिष्यामि तन्नामवदो तत्सत्तारमवदो अवदवत्तारम् ओम शान्ति शान्ति शान्तिः शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्ब्रह्मः पुष्पाभिषेको अस्तु सर्वारिष्टशान्तिरस्तु जय बोलो गणेश महाराज की महागणपति भगवान की महागणपति देवताभ्यो नमो नमः प्रार्थना नमस्कारान् समर्पयामि
ओम नमो वाचेय चोदिताय च निदितागस्ये वाचे नमो नमो वाचे नमो वाचस्पदये नमर्षिभ्यो मन्त्रगद्भ्यो मन्त्रपदिभ्यो मामामशयो मन्त्रगतो मन्त्रपदय अनातुर्माहमषेर्मन्त्रगतो मन्त्रपदेम्बराना वैश्वदेवीयं वाणमत्यादिकम् विष्णोहेन्यावं शिवामदस्तां विस्तां देवेभ्यः शर्मवेद्यो शर्म पृथिवी शर्म विश्वपदं जगतो शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तरणमुपस्तरणं मे प्रजाये पशूनां भूयादमुपस्तरणमहं प्रजाये पशूनां भूयासंसन्धानापानो वामाहादिष्टं मयि मेधां मयि प्रजां मयि यज्ञस्तेजोदधानमयि मेधां मयि प्रजां मयि इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो धातु दधातु बोलो गणेश महाराज के बोलो गणेश महाराज के बोलो गणेश महाराज के स्वतंत्रतः प्रणादिकारजेवसो अभेयमस्सकेनां वेदादिरतूणां कदम्भवास्योतिभिः अयस्तु पर्णोपसेधरन्त्रं भयमेधार्षयोनाथमानाः अबद्धां तमोर्महे शन्नो देवी रविश्रायान् आवो भवन्ति वेदये शन्यो रविश्रावन्तनः ईशानावार्याः हेन्तेश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्राः आपोषतस्मास्तस्मै भूयासुर्योऽस्मान् वेष्टयन्ति वयम् विष्मः आपो हेरणाक्षरे तस्मारङ्गमाभो यस्य क्षयन्मथा आपो जनयथा जनः भद्रं कर्णे विष्णुयामदेवाः भद्रं मस्येमाच्य भजत्राः त्रैरङ्गैः स्तुष्टवागं संस्तनोभिः यसेवरेवेदव्यदायः तस्मिन्न्द्रावत्यश्चराः तस्मिन् पूर्णा विश्ववेदाः तस्मिन्नोक्ताक्षरष्टनेः ॐ शान्ति शान्ति शान्तिः महागणाधिपतिर्देवताभ्यो नमो नमः तत्त्वसाध्यै कुटुम्बादेः तन्नो दन्ति प्रचोदयात् आत्मरमादेवी शतमूलाशताङ्कर सर्वं भवं भूरवारुक्तप्राशने काण्डाकाण्डाबलहं तीव्रशक्तरि देवानो दूरनेत्रहस्तस्येन तस्यास्ते देवी श्रीविधिम अभिधायं नक्षत्रां ते नक्षत्रां ते नक्षत्रां ते बन्धः तेषा धारयिष्यामि नक्षत्रां भयगते महागणाधिपतये नमः मदाभिषेको अस्तु धन्याभिषेको अस्तु पुष्पाभिषेको अस्तु करुणाष्टकान्तरस्तु महागणाधिपतिदेवताभ्यो नमः नमो ब्रह्मणे नमो तस्मै नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्ति शान्ति शान्तिः तस्मै गणपतिदेवताभ्यो नमः नमस्कारान् समर्पयामि तत्पुरुषार्थम् जय बोलो गणेश महाराज की लक्ष्मी गणपति भगवान की माता महाराज की महागणाधिपतये नमः नमस्कारान् समर्पयामि जय बोलो गणेश महाराज महागणाधिपतये नमः नमस्कारान् समर्पयामि स्वामी आ जाओ स्वामी भगवान की जय स्वामी చాలా पैकेट ఆయన